उदुत्तमम् वरुणपाशमस्मदमाधमम् विमध्यमग्श्रथाय अथा वयमादित्यव्रते तवानागसो अदितये स्याम अस्तभ्नाद्या वृषभो अन्तरिक्षममिमेतवरिमानम् पृथिव्या आसीदद्विश्वा भुवनानि सम्राट् विश्वे तानि वरुणस्य व्रतानि यत्किञ्चेदम् वरुणदैव्ये जनेभिद्रोहम् मनुष्याश्च नामसि अचिर्तीयत्तव धर्मा ययोऽपि ममानस्तस्मादेन सो देवरीरिषः कितवासो यद्विरिपुन्न दीमियद्वाघा सत्यमुदयन्न विद्मा सर्वाता विश्वशिशिरेव देवाथादे श्याममरुणप्रिया सह अवदेहेणो वरुणनमोभिरवयज्ञेभिरीमहे हविद्भिः क्षयन्नस्मभ्यमसुरप्रचेतो राजन्नेनागुंसि शिश्रथः कृतानि तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह भोद्युरुषगुंसमान आयुः प्रमोषीः।